यानि चौषधजालानि तस्मिन् जातानि पर्वते विषघ्नान्यपि नागानां नखेषु शमितं विषम् भिद्यतेयं गिरिर्भूतैः इति मत्वा तपस्विनः त्रस्ता विद्याधरास्तस्मात् उत्पेतु स्त्रीगणैः सह पानभूमिगतं हित्वा हैममासवभाजनम् पात्राणि च महारुहाणि करकांश्च हिरण्मयान् लेह्यानुच्चावचान् भक्ष्यान् मांसानि विविधानि च आरुषभाणि च चर्माणि खड्गांश्च कनकात्सरून् कृतकण्ठगुणाः क्षीबा रक्तमाल्यानुलेपनाः रक्ताक्षाः पुष्कराक्षाश्च गगनं प्रतिपेदिरे हारनूपुरकेयूरपारिहार्यधरा स्त्रियः विस्मिताः सस्मितास्तस्तुः आकाशे रमणैः सह दर्शयन्तो महाविद्यान् विद्याधरमहर्षयः सहितास्तस्तुराकाशे वीक्षाञ्चक्रुश्च पर्वतम् शुश्रुवुश्च तदा शब्दं ऋषीणां भावितात्मनां चारणानां च सिद्धानां स्थितानां विमलेऽम्बरे एष पर्वतसङ्काशो हनुमान् मारुतात्मजः तितीरुषति महावेगः समुद्रं मकरालयम् रामार्थं वानरार्थं च चिकीर्षन् कर्म दुष्करं समुद्रस्य परं पारं दुष्प्रापं प्राप्तुमिच्छति